अथ 85तमः सर्गः। एवमुक्तस्तु भरतो निषादाधिपतिम् गुहम् प्रत्युवाच महाप्राज्ञो वाक्यम् हेत्वर्थसंहितम्। ऊर्जितः खलु ते कामः कृतो मम गुरोः सखे, यो मे त्वमीदृशीम् सेनामभ्यर्चयितुमिच्छसि। इत्युक्त्वा स महातेजा गुहम् वचनमुत्तमम् अब्रवीद्भरतः श्रीमान् पन्थानम् दर्शयन् पुनः। कतरेण गमिष्यामि भरद्वाजाश्रमम् यथा, गहनोऽयम् भृशम् देशो गङ्गानूपो दुरत्ययः। तस्य तद्वचनम् श्रुत्वा राजपुत्रस्य धीमतः अब्रवीत् प्राञ्जलिर्भूत्वा गुहो गहनगोचरः। दाशास्त्वनुगमिष्यन्ति देशज्ञाः सुसमाहिताः, अहम् चानुगमिष्यामि राजपुत्रमहाबल। कच्चिन्न दुष्टो व्रजसि रामस्याक्लिष्टकर्मणः, इयम् ते महती सेना शङ्काम् जनयतीव मे। तमेवमभिभाषन्तमाकाश इव निर्मलः। भरतश्लक्ष्णया वाचा गुहम् वचनमब्रवीत्, मा भूत्सकालो यत्कष्टम् न माम् शङ्कितुमर्हसि। राघवः स हि मे भ्राता ज्येष्ठः पितृसमो मतः, तन्निवर्तयितुम् यामि काकुत्स्थम् वनवासिनम्। बुद्धिरन्या न मे कार्या गुह सत्यम् ब्रवीमि ते। स तु संहृष्टवदनः श्रुत्वा भरतभाषितम् पुनरेवाब्रवीद्वाक्यम् भरतम् प्रतिहर्षितः। धन्यस्त्वम् न त्वया तुल्यम् पश्यामि जगतीतले, अयत्नादागतम् राज्यम् यस्त्वम् त्यक्तुमिहेच्छसि। शाश्वती खलु ते कीर्तिर्लोकाननुचरिष्यति, यस्त्वम् कृच्छ्रगतम् रामम् प्रत्यानयितुमिच्छसि। एवम् सम्भाषमाणस्य गुहस्य भरतम् तदा बभौ नष्टप्रभः सूर्यो रजनीचाभ्यवर्तत। सन्निवेश्य सताम् सेनाम् गुहेन परितोषितः, शत्रुघ्नेन समम् श्रीमान् शयनम् पुनरागमत्। रामचिन्तामयः शोको भरतस्य महात्मनः, उपस्थितो ह्यनर्हस्य धर्मप्रेक्षस्य तादृशः। अन्तर्दाहेन दहनः सन्तापयति राघवम्, वनदाहाग्निसन्तप्तम् गूढोऽग्निरिवपादपम्। प्रसृतः सर्वगात्रेभ्यः स्वेदम् शोकाग्निसम्भवम्, यथा सूर्यांशु सन्तप्तो हिमवान् प्रसृतो हिमम्। ध्याननिर्दरशैलेन विनिश्वसित धातुना, दैन्यपादपसङ्गेन शोकायासाधिशृङ्गिणा। प्रमोहानन्तसत्त्वेन सन्तापौषधिवेणुना, आक्रान्तो दुःखशैलेन महता कैकयीसुतः। विनिश्वसन् वै भृशदुर्मनास्ततः प्रमूढसंज्ञः परमापदम् गतः। शमम् न लेभे हृदयज्वरार्दितो नरर्षभो यूथ हतो यथर्षभः। गुहेन सार्धम् भरतः समागतो महानुभावः स जनः समाहितः। सुदुर्मनास्तम् भरतम् तदा पुनर्गुहः समाश्वासयदग्रजम् प्रति। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 85तमः सर्गः।